मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् दानहंसः सैन्यान् वै सर्वनेवाभ्यसूदयं ततः पुनदशग्रीव पुत्रमक्षं महाबलं बहुवीराक्षसैः सार्धं प्रेक्षयामास रावणः तं तु मन्दोदरिपुत्रं कुमारं रणपण्डितं सहसाकं समुत्क्रान्तं पादयोश्च गृहीतवान् तमासीनं शतगुणं ब्राह्मयित्वा वयपेक्षयं तमैक्षमहागतं भग्नं निशम्य शतशानन तद इन्द्रजितं नाम द्वितीयं रावणसुतं व्याधिदेशशुजङ्कृतो बलीनं युद्धदुर्मदं तच्चाभ्यहं बलं सर्वं तं च राक्षसपुङ्गवं नष्टौ जशं रणे कृत्वा परं हर्षमुपागमं महता हि महाबाहु प्रत्ययेन महाबल प्रेक्षितो रावणेनैव सह वीरैर्मदोत्कटैः सोऽगुवीक्ष्य हीमां भूत्वा स्वसैन्यं सवामर्दितं ब्राह्मोऽस्त्रेण स तु मां प्रबध्नातिवेगिते रज्जुभिश्चाभिपतन्ति ततो मां तत्र राक्षसा रावणस्य समीपं च गृहीत्वा मां मुपानयन् दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना।